Competition 5. Moo Barbie Nanda. Amu Simran Sahu. Are you kidding me? Eighty to Bahut Roko Alga Alga Garu Ashanti. Two go Garu Ashu. Moo Barbie Kerry Garu Ashu Chicago Pitbele. Two go Garu Ashu. Are you Moo Barbie Sidu Nipperville Garu Ashu? Say for a match of it, and match of singers, some of the Pokhara Handi. Huh? I'll say match of Pokhara Rano. Poko? It is a Poko Kitchenati, it is a Kali Poko here, Chanti. And a Pokhari, it is a match of a Parandi. It is a Poko and a Parandi. It is a Poko and so is the boss, which is the Amosta got talent to do that next to that. Hi, Chalichalichalich, I'm in Adam Kalibabe. I hope all I'm going to rank this out of. गीतो गाय वाली थी हां हां चलंतो आमे तो ओडिया लोक हेलो अब अमर सब जिंस भगवान का नाम देके आरंभ है ए प्रोग्राम ता भी भगवान का नाम देके आरंभ हम हां चलो देखि बारे अमर प्रथम प्रतियोगी हो चंदी भाई भौनी शिवांश और शिवांगी पाड़ी चिकागो से माने परफॉर्म करिवे 15 चैप्टर भगवान गीता लो से माने छोटा लो सिखु चंदी चिन्मय मिशन चलो देखिबा होची शिवांश पार्टी अमरना शिवांगी पार्टी आमे भगवत गीता रो पंचदश अध्याय का पढ़बो ओम श्री परमात्मने नमः अथ द्वादश अध्याय अर्जुन उवाच ऊर्ध्वमूलमथ शाखं अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्थं वेद स वेदमित अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवादाः अधश्च मूलान्यनुसन्ततानि कर्माणुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चाग्निर्न च संप्रतिष्ठाः अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिप्रसृता पुराणी निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वे विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यत्कत्वा न निवर्तन्ते तद्धाम परमं मम ममेवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि पश्यति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीद्वैतानि संज्ञाति वायुर्गन्धानि वाषयात् श्रोत्रं चक्षुस्पर्शनं च दसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यदन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यदन्तोऽप्यगदात्मानः
नैनं पश्यन्त्य चेतसः यदा दिव्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामा विश्वचभूतानि धारयाम्यहमोजसा पुष्णानि चौषधीः सर्वः सोमो भूद्वानसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचान्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मन्त्रस्मृतिज्ञानमपोहनञ्च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहं वामिहो पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो नो यत्रयमाविश्यः विभत्यज्ञ ईश्वरः यस्मात्सरमीको स सर्वविभजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतत् भूत्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सत् इति श्रीमद्भगवद्गीतासु परिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः